Slokas 826 to 875, the 34th and 35th Stabakams, Prarthana in Harini and Induvadana Vrittams. These two chapters are special prayers to the Mother. They are 1. Sri Ramana Maharishi, who prefers silent communication, should instruct through conversations too. 2. I, that is Nayana, should know the mission of his life and fulfill the same. Note, Nayana's repeated appeal to the Mother here to know the mission of life is on behalf of us also, and it is answered by Bhagavan Ramana through Nayana himself in his teaching that we should inquire the source of our own existence and thereby attain the bliss which is our own inherent nature. 3. The Mother should take care of the welfare of the Bharata Bhumi, that is, the attainment of political independence. A few slokas here are in the form of Ninda Stuti also. विदित महिमा विश्वाधानात् अनेक विधाद्भुतात् कथित चरित सर्वालोक प्रताप विवर्धनात् प्रकटित गुणः पापध्वान्त प्रसार निरोधनात् प्रदिशतु शिवाहासो भासाम् निधिः कुशलानि मे. शाम्बलम् बहुविधधता काली मातावतात्पदसेविनम् जगत् अधिपया सिद्धम् दोग्ध्रयाथवोत रसज्ञया मुनिजननुतम् देवी मन्त्रम् जपेद्यदि मानवः अमृत जलधीभूतः पूतः प्रयोग विशेषवित् सहैव वसुधा लोके धारागिरामभिवर्षति. इमम् अभिमुखी भूता शातोदरी कमलालया घटापूर्णाभ्यर्णम् समित्य निषेवति सविबुधमिदं विश्वं तस्य प्रयाति पुनर्वशम् प्रथितयशसां सिद्धीनां चाप्यमुं भजतेष्टकम्. विमलधियस्तस्य क्रोधादृकं बुधु तद्युति रिपुजनवधूकण्डा भोगो भवेधुत पाण्डुरः सपदि भुवनव्याप्तं चाप्तैः प्रमाणपुरःसरं भणितमजरं भद्रं ज्योतिः परं हृदि भासते. वंश
वशे त्वमीश्वरी रक्षिका अपि असृजति जलं मेघे मोघे त्वमीश्वरी रक्षिका। भगवति निचौ साक्षात् पुत्रौ बृहस्पति पावकौ गणपति गुहावेतौ वेषांतरौ व्यवहारतः भरत धरणी खंडे हेतुः कुतः कृत संभवौ कलकलयुते काले देवी व्यताः कथयद्रुतम्। स्वीयस्थाने किमत्र समागतो नवदसि कुतः कार्यं तस्मै कुलाचलकन्यके। परिभणति चेत् शिष्यौ व्योहि महाद्भुतः संगतिर्जननि रमणो योगी शानस्ततो बहुनो फलम् अमिततमया दृष्टे शक्त्या कदा सरणिं नयेत् अपथपतितं धात्रीलोकं तदेव पदाम्बिके। सवित्रिते किमपि भुवि वा कार्यं कर्तुं नियोजितवत्स्यसि। व्रजति विलयं स्नेहो दूरप्रवासवशादिति प्रवदति बुधः कश्चित् सत्यम् प्रभाति तदंबिके। भगवति निजे कुक्षौ जातं दिवो धरणे कथं स्मृति सरणितो दूरे हाहाकरो शिरुषा यथा। वचसि च महद्भाग्यं श्लाघ्यं यदीड्यतमे भवत् तदैगलितं मत्तो वित्तत्रयं भवतो भुवि। कृतमयि मया पापं घोरं सुकर्मसु संगिनं यदहमदयो विघ्नं नृणां मुहुर्मुहुराचरम् अतिकटुफलं तस्यास्नामि श्रुतो नरविग्रहं प्रमथनृपतेर्जायि माये जनन्यवमामि मम। संदेहं वा परोक्ष कृपावशात् अपि सुरनुते लग्ना कार्यांतरे किमुतादया।
अधिशिवे माहात्म्यं ते भणन्ति महर्षयो मनसि करुणान न्यूना ते यथा प्रथिता कथाः तदिदं अखिलं मिथ्या स्यादित्य साध्यमुदीरितुं यतसि विमुखी पुत्री किं वा भवेदिह कारणम्। तथापि न पार्वती स्मरस कृति मम दीनं पुत्रं तदेव ममाधिकम्। न भवति सुधाधारा वर्षादयं मुदितस्तनं मधुमतमुषां वाचां सर्गान्न चाप्ययमुद्धतः तव पदयुगे निष्ठालाभान्न तृप्यति चाप्ययम् भगवति चिरात् सन्देशं ते सुतः प्रतिवीक्षते। यथा परिदृश्यते स्फुटमभयदे वक्तुं किञ्चिच्छ्रमं त्वमुरीकुरु। न मम परमे मुक्ता वाशा न वा विभवाष्टके न च कच घटा पूर्णायां वामहेश्वरि संपदि न च मधुमुचां वाचां सर्गे निरर्गलवैभवी मुनिभुवि कुतो जातः सोऽहं तदेव समीर्यताम्। ज्ञानं सवित्रि ततः परं मुनिभुवि भवे हेतुं ज्ञातुं मृगाक्षिपुरद्विषः। यति तव कृपा पुत्रे भक्ते पदाम्बुजवन्दिनि व्रतशत कृशे शीर्षां भोजामृतं त्वयि जुह्वति भरतधरणी सेवालोले भव प्रिय भामिनी स्वयं उपदिशामुष्मै योग्यं विधानमनाविलम्। तनुभुवि मयि प्रीत्या वाम्पत्रिलोकविधायिके पदयुगरते वात्सल्याद्वा पुरारि पुरन्ध्रिके
स्वविमलयशो गानासक्ते कृपावशतोऽथवा परुषम् अजरे मौनम् त्यक्त्वा स्फुटीकुरु मे गतिम्। जयतु गणपस्तस्य क्षेमं विधातु मना मुनिः। जयतु रमणस्तस्याचार्यो महर्षिकुलाचलो। जयतु च तयोर्माता पूता महिषविलासिनी। गणपति मुनीरेषा भाषाविधां हृदयंगमा सुखविसुहृदशब्दैः अत्युज्ज्वला हरिणी ततिः। ललितचतुरैर्भावैर्यान्ति सुरूपवनान्तरम् मदयतु मनः कामारातिर्निशान्तमृगीदृशः। विविधाकृतिमध्ये द्विजसमूहे पाहि गतिहीन अखिलेश्वरि कुलं नः। देहि बहुकाल भजकाय वरमेतं याहि नगनन्दिनि यशस्य शिवलक्षम्। यस्य मनुजस्य हृदयेऽस्ति सदयेति नाकचरसेव्यमयि पादसरसीजम्। तं भजति पद्ममुखि पद्मवनवासा लाभभवने भवतु नामरपुरोधाः। कललनाकच सुमैः कृतबलिं ते यो भजति पादघृणिमालिनम् अनन्ते। विस्तरति नूनमयमस्तमितमोहः शोकतिमिरं सकललोकगणमातः। शीतकरदर्पहर वक्त्रजलजाति शीतगिरिनन्दिनी
त्रयस्य तव पादसरसीजे शक्तिधर मातर नलाक्ष गृहनाथे पूर्णशशि जैत्रमुखि पुण्यपुरुषोऽसौ स्वर्णशिखरीव बुधलोकशरणं स्यात् वेदि जनवाद विषयस्य प्रीतियुतलोकतति शोकशमनस्य वेतन विवर्जित भटो यमहमङ्घ्रेश्चीतकरपोतधर पुण्यवनिते ते शिलावदये नो वदसि कृत्यं नास्ति तव राज्यपटु बुद्धिरिति सत्यम् आदिशयथार्हकरणीय कृति नित्यं राज्ञि भुवनस्य चरणाम्बुरुकभृत्यम् वज्रधर मुख्य सुर संचय किरीटस्थापित महार्घमणि रंजित नखाया जीवित मदायि जगदीश्वरि मदीयं पादजलजाय तव पालय नु माम किल पादयुग किंकर समूहं हंसि किल पापतति मापदिनुतात्वं दन्ति वदन प्रसुवदन्ति मतिमन्तो नानृतमिदं भवतु नाकि जनवर्गे घन
केशी चरणी तवलुठन्तम् आपदिनिमग्रमिममाश्रितमनाथम् नन्दिहय सुन्दरिन पालयसि केन घोषमयमम्ब विदधाति पदलग्नो नावसि पुराणि किमु नारि बधिरासि सूरबृंदनुति भाषित हृतं वा कर्णयुगलं तव कपालिकुलयोषे अम्बभव बिंब फल कल्परद जीले शंबर सपत्न बलकारी बहुलीले रागमृत भानु मुकुट मदैत्री तं कुरु ततः परमुरीकृतमदर्थम् निर्मलसुधाकर कलाकलितमस्ते धर्मरथ पालिनी दयावती नमस्ते एतमवदेवि चरणां गुरुः बन्धुं शीतधरणी धरसुते गमयनान्धुम् गामिनी दरिद्रमयि मत्या क्षुद्रमिव शोच्यमिमघ्रि जलजाप्तं रुद्रदयिते जननि पाहि न जहि तव पादकमले स्थितिरजस्रं नास्ति परदुःख विवशे हृति तु शान्तिः अस्तु करुणे अयमस्तु मतिलोपः कष्टमिदमम्ब मम भूरि परिशिष्टम् मम भेदमतिरस्तु मम पक्षो यत्नभरतास्तु मम मास्तु च विमोक्षः मोक्षमयि वेद्मि कुलकष्टततिमोक्षं प्रेषय सकृत्तव महेश्वरि कटाक्षम् यशसीशवधुजिष्णुमुखवन्दी अम्ब करुणां कुरु शिवंकरि निरङ्ग स्वच्छकिरणार्भकविभूषितललाटे Slokas 876 to 900, the 36th stavakam, Prakirnakam in Thunaka Vrittam,
This tabakam is also a set of prayers to the Divine Mother. స్థలీ విలోలహారమౌక్తి వ్రాతీధి ప్రధాన బద్ధ సౌహృదా సదా అంధకారి కామినీ దరస్మి తద్యుతిర్ధునో త్వంధకారమంతరంగవాసినం ఘనం మమ పంకజేధృతానరైరబాహ్యభక్తి పాణి పంకజేధృతానవేందుఖండధారిణ చారుహేమహంసకామనోజ్ఞరక్తకంకణ లోకజాలపాలిని పునాతు మాం విలాసిని కుమలాలికాంతదంత పంక్తిక కుండలాను బింబశోభి శుద్ధ గండ మండల విభ్రతీరతీశవేత్ర విభ్రమం భ్రువోర్యుగం శుభ్రభానుశేఖరస్య సుందరి ప్రణమ్యతే ఆదినాథ చూడ చిత్తరంగ నర్తకి మందహాస సుందరాస్య పంకజానగాత్మజా దీన పోష కృత్య నిత్య బద్ధ బుద్ధిరవ్యయ గృహ్యతే గణాధిపేన సర్వతో నృణాం పదే కులాధినాథ బాలికాలి కుంతల జంగమేవ కాపి తప్త హేమసాల భంజికా భక్తియుక్త లోక శోక వారణాయ దీక్షిత శీత శీత వీక్షిత లఘుస్యత దఘం మమ
मध्यमस्थलि सुधा घटोपमस्तनि कृष्ण सारलोचना कुमुद्वती प्रियानना भूविलास धूत धैर्य कांचनाद्रिकार्मुका काचिदिक्षुकार्मुकस्य जीविका जयत्युमा प्रभा विजृंभितांबुसंभव काममित्र वामनेत्र धाम तृप्त कैरवा एकतः परः पुमान् परावरांगनान्यतः शुभ्रकीर्तिर्येकमूर्तिरादधातु नः शिवम् पद्मवंश काननानलच्छट वारणारि सार्वभौम वाहना घनालका नन्दिवाहनस्य कापि नेत्र नन्दिनी सुधा नेत्रलाञ्छितालिका सुतं पुनातु कालिका चंद्रमंडल प्रभाविडंबनान पर्वदाधिनाथ वंश पावनी सनातनी गर्वगंधनाशिनी विभावरी विचारिणां सर्वचित्तनायिका करोतु मंगलं मम यया निरन्तनं च पच्यति संस्फुरत्य शेषभूतहार्तपीठिकासुया श्वासदृष्टि संविदूष्मनादवारिवर्त्मभिर्यामुपासते विदो नमामि तां परात्परा शायिनी कुलं चिराय
यथा विधि द्विजातयो यजन्ति याम ब्रह्मणा यथा श्रुतं स्तुवन्ति यामधीतिनः चेतसा यथा गुरुक्ति चिन्तयन्ति याम विदः सा परा जगत्त्रयी चरण्यजा जयत्युमा सुधा मरीचि सुंदरास्य मंडला फुल्ल पद्म पत्र दीर्घ संप्रसन्न लोचना पुण्य भूनि शेवणाय पुत्रमेत मुद्यतम पूर्ण काम मादधातु पादलग्नमंबिका मनोहरातिशक्वरी वर्गयेश नाट्यकारि निर्जरी गणो यथा लोकजाल चक्रवर्ति पुण्ययोषितो वरः सम्मदाय साधु कष्टवारणाय कल्पताम्।